विहरति
Wow.
सरसि
पिबतां चकोराणामासीत् अतिरसतया चञ्चुजडिमा अदस्ते शीतांशोः अमृतलहरी माङ्गरुचयः पिबन्ति स्वच्छन्दं दिशि दिशि वृषं काञ्चिकटिया अविश्रान्तं पत्युः गुणगणकथामृतं जपा जपा पुष्पच्छाया तव जननि जिह्वा जयति सा यदाग्रासीनायाः स्फटिकदृशदक्षच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा रणे चित्वा दैत्यान् अपहृतशिरस्त्रैकवचिभिः निवृत्तैश्चण्डां त्रिपुरहरनिर्माल्यविमुखैः विशाखेन्द्रोपेन्द्रैः शशिविशदकर्पूरशकला विलीयन्ते मातः तव वदनताम्बूलकमलाः विपञ्चा गायन्ति विविधमपदानं पशुपतेः त्वयारब्धे वक्तुं चलितशिरसा साधुवचने तदीयै माधुर्यै अपरपिततन्त्रीकरवां निजामीनं वाणी निचलयति चोलेन निवृतं कराग्रेण सृष्टं तुहिनगिरिना वत्सलतया गिरीशेनोदस्तं मोदगरपानाकुलतया करग्राह्यं शम्भोः मुखमुकुरवृन्तं गिरिसुते कथङ्कारं ब्रूमः तव शुभगमौपम्यरहितं भुजास्तेषा नित्यं पुरतमयितुं कण्टकवती तव ग्रीवा दत्ते मुखकमलनालक्ष्यमियं स्वरश्वेता काला गरुबहुलजम्बालमलिना मृणालीरालित्यं वहति यददोहारलतिका घने रेखास्तिस्रो गतिगमगीतैकनिपुणे विवाहव्यानन्द प्रगुणगुणसङ्ख्या प्रतिभुवः विराजन्ते नानाविधमधुररागाकरभुवां त्रयाणां ग्रामाणां सिरिनियमसीमानैवते गुणालीवृद्वीनां तव भुजलतानां च तसृणां चकोभिः सौन्दर्यं सरसिजभवस्तौति वदनैः नखेभ्यः सन्त्रस्यन् प्रथममदनारन्धकरिपोः चतुर्णां शीर्षाणां सममगलहस्तार्पणक्रियां नगानामुद्योतैः नवनलिनरागं विहसतां कराणां ते कान्तिं कथय कथयामं कथमुमे तया चित्वा साम्यं भजतु कलया हन्तकमलं यदि क्रीडं लक्ष्मीचरणकरलाक्षासजनं समं देवी स्कन्दद्विपवदनपीतं स्तनयुगं तवेदं न खेदं हरतु सततं प्रस्तुतमुखं यदा लोक्याशङ्का गुलितहृदयो हासजनकः स्वकुम्भौ हेरम्बः परिवृषति हस्तेन जगति अमोदे वक्षोजौ अमृतरसमाणिक्यकुतुकौ न सन्देहस्पन्दो न पतिपदागे मनसि पिबन्तौ तौ यस्मात् अविदितवधू सङ्गरसिकौ कुमारावत्यापि दिरगवदनप्रौञ्चदनौ वहत्यम्बस्तम्बेरमदनुजकुम्भप्रकृतिभिः
समुत्तस्थौ तस्मात् अचलतनये धूमलतिका जनस्तां जानीते तव जननि रोमावलिरिति यदेतत्कालिन्दी तनुतरतरङ्गाकृति शिवे सुषे मध्ये किञ्चित् जननि तव यद्भाति सुधियां विमर्तादन्योन्यं कुचकलशयोरन्तरगतं तनोभूतं व्योमा प्रविशदिव नाभिं कुहरिणीं स्थिरो गङ्गावर्तः स्तनमुकुलरोमावनिरता कलावालं कुण्डं कुसुमशरतेजो बुधभुजः प्रदेवीलागारं किमपि तव नाभिर्गिरिसुते विरद्वारं सिद्धेः गिरिशयनानां विजयते निसर्गक्षीणस्य स्तनतटभरेण प्रमजुषो नमन्मोदे नारीतिरकशनकैस्तृत्यदैव चिरं ते मध्यस्य त्रुटितटमिनी तीरतरुणा समावस्थास्तेनो भवतु कुशलं शैलतनये कुचौ सद्यस्विद्यत्तटघटितपूर्वासविहरौ प्रशन्तौ दोर्मूले कनकगतशाभौ कलयता तव दातुं भङ्गात् अलमितिवलग्नं तनुभुवा त्रिधानन्दं देवी त्रिवलितवनीवल्लिविरवा गुरुत्वं विस्तारं क्षितिधरपति पार्वति निजा निरम्बादाचित्य परिहरणरूपेण निगते अतस्ते विस्तीर्णो गुरुरयमशेषां वसुमतीम् इदं वक्राकारः स्थगयति लघुत्वं नयति च करीन्द्राणां शुण्डान् कनककदलीकाण्डपटलीम् उभाभ्यामोरोभ्याम् उभयमपि निर्जित्य भवति सुहृदाभ्यां पत्युः प्रणतिकठिनाभ्यां गिरिसुते विधिज्ञे जानोभ्यां विपुलकरिकुम्भद्वयमसि अराजेतुं रुद्रं विगुणशरगर्भौ गिरिसुते विशङ्गौ जङ्केते विषमविशिखो बाणमकृता यदग्रे दृश्यन्ते दशशरफलापादयुगलीनखाग्रच्छद्मानः सुरमकुटशाणैकनिशिताः श्रुतीनां मूर्धानो ददति तव यौ शेखरदया महाकेतौ मातः शिरसि दयया देहि चरणौ ययोपाद्यं पातः पशुपतिजटाजूटतटनी ययोर्लाक्षा लक्ष्मीः अरुणहरिचूडामणिरुचिः नमो वाकं भ्रूमो नयनरमणीयाय पदयोः तवास्मै द्वन्द्वाय सुररुचिरसालक्तकमले असूयत्यत्यन्तं यदभिहननाय स्पृहयते पशूनामीशानः प्रमदवनकङ्के वितरवे वृषा कृत्वा गोत्रस्खलनमथवैलक्ष्यनमितं ललाटे भट्टारं चरणकमले ताडयति ते चिरादन्तशल्यं दहनकृतमुन्मूलितवता तुलाकोटिग्वाणैः किरीटमीशानरिपुणा हिमानी हन्तव्यं हिमगिरिनिवासाय
नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा बाहुभ्याम् उभयमनकाले पुरविदा यदा दायान्यस्तं दृशहृदयमानेन मनसा नखैर्नागस्त्रीणां करकमलसङ्कोचशशिभिः तरोणां दिव्यानाम् असदैव ते चण्डिचरणौ फलानि स्वस्तेर्यः किसलयकराग्रेण ददतां दरिद्रेभ्यो भद्रां श्रियमधिशमह्नाय ददतौ ददाने दीनेभ्यः श्रियमनिशमाशानुसर्गिम् अमन्तं सौन्दर्यं प्रकरमकरन्दं विकिरति तवास्मिन् मन्दारस्तवकसुभगे यातु चरणे श्रीमज्जन्मञ्जीवः करणचरणं षट्चरणताम् पदन्यासं क्रीडा परिचयमिवारब्धु मनसः करन्तस्ते खेलं पवनकलहंसान जगति अधस्तेषां शिक्षां सुभगमणिमञ्जीररणितचलादाचक्षाणं चरणकमलं चारुचरिते गतास्ते मञ्चत्वं गृहिणहरिरुद्रेश्वरभृता शिवस्वच्छाया घटितकपटप्रच्छदपटः त्वदीयानां भासां प्रतिफलनरागादनतया शरीरे शृङ्गारो रसैव दृशान्तोऽपि कुसुमम् अरालाकेशेषु प्रकृतिसरसा मन्दहसिते शिरीषा वाचित्रे दृशद्वलशोभाकुततते दृशं तन्वी मध्ये ऋतुरसिकारोहविषये जगद्गातुं शम्भोः जयति करुणा